नमस्कारः। अहं यदा किञ्चित् चिन्तयन् आसं तदानीं काचित् सङ्ख्यामयी प्रहेलिका मम स्मृतिपथे प्रविष्टा। सा अस्ति चतुर्थजः पञ्चमगः दृष्ट्वा तु प्रथमात्मजां तृतीयं तत्र निक्षिप्य द्वितीयमतरत् पुनः। अस्याः अर्थः चतुर्थजः चतुर्थस्य पुत्रः पंचमगः पंचममार्गेण गत्वा दृष्ट्वा तु प्रथमात्मजां प्रथमस्य उत प्रथमायाः पुत्रीं दृष्ट्वा तृतीयं तत्र निक्षिप्य नाम तृतीयपदार्थं तत्र स्थापयित्वा द्वितीयम् अतरत् पुनः द्वितीयं तीर्त्वा पुनः आगतवान् इति प्रहेलिका। इयं प्रहेलिका रामायणसम्बद्धा वर्तते। अत्र चतुर्थः कः, पञ्चमः कः, तृतीयः कः, प्रथमः कः इत्यादिकं विचिन्त्य कामेण्ट् बाक्स् मध्ये वदत।